एकविंशः सर्गः रावणतिरस्करणम्। तस्य तद्वचनं श्रुत्वा सीता रौद्रस्य रक्षसः आर्तादीनस्वरादीनं प्रत्युवाच शनैर्वचः। दुःखाता रुदती सीता वेपमाना तपस्विनी चिन्तयति वरारोहा पतिमेव पतिव्रता। तृणमन्तरतः कृत्वा प्रत्युवाच शुचिस्मिता निवर्तय मनोमत्तः स्वजने क्रियतां मनः न मां प्रार्थयितुं युक्तं सुसिद्धेमिव पापकृत्। अकार्यं न मया कार्यम् एकपत्न्या विगर्हितं कुलं सम्प्राप्तया पुण्यं कुले महती जातया। एवमुक्त्वा त्वयि रावणं तं यशस्विनी राक्षसं पृष्ठतः कृत्वा भूयो वचनम् अब्रवीत्। नाहमौपैकी भार्या परभार्या सती तव साधु धर्ममवेक्षस्व साधु साधु व्रतं चर यथा तव तथान्येषां दारारक्ष्यानि चाचर। आत्मानम् उपमां कृत्वा स्वेषु दारेषु रम्यताम् अतुष्टं स्वेषु दारेषु चपलं चलितेन्द्रियं नयन्ति निकृति प्रज्ञं परदाराः पराभवम्। इह सन्तो न वासन्ति ततो वा नानुवर्तसे तथा हि विपरीताः ते बुद्धिराचारवर्जिता। वचो मिथ्या प्रणीतात्मा पत्यमुक्तं विचक्षणैः राक्षसानामभावाय त्वं वा न प्रतिपद्यसे। कृतात्मानमासाध्य राजानमनये रतं समृद्धानि विनश्यन्ति राष्ट्राणि नगराणि च। तदेयं त्वां समासाद्य लङ्कारत्नौकसङ्कुला अपराधात् त्वयि कस्य न चिरात् विनशिष्यति। स्वकृते हन्यमानस्य रावणा दीर्घदर्शिनः अभिनन्दन्ति भूतानि विनाशे पापकर्मणः। एवं त्वां पापकर्माणं वक्ष्यन्ति निकृता जनाः तद्व्यसनं प्राप्तो रौद्र इत्येव हर्षिताः। शक्या लोभयितुं नाहमैश्वर्येण धनेन वा अनन्या राघवेणाहं भास्करेण प्रभायता। उपधाय भुजं तस्य लोकनाथस्य सत्कृतं कथं नामोपधास्यामि भुजमन्यस्य कस्यचित्। अहमौपैकी भार्या तस्यैव वसुधापतेः रतस्नातस्य धीरस्य विद्येव विदितात्मनः। साधु रावण रामेण मां समानय दुःखितां वने वासितया सार्धं करेण्वेव गजाधिपम्। मित्रमौपैकं कर्तुं रामः स्थानं परीक्षता वदं चानिच्छता घोरं त्वयासौ पुरुषर्षभः। विदितः स हि धर्मज्ञः शरणागतवत्सलः येन मैत्री भवतु ते यदि जीवितुम् इच्छसि। प्रसादयस्व त्वं चैनं शरणागतवत्सलं मां चास्मै प्रयतो भूत्वा निर्यातयितुमर्हसि। एवं हि ते भवेत् स्वस्ति सम्प्रदाय रघुतमे अन्यथा त्वं हि कुर्वाणो वदं प्राप्स्यसि रावण। वर्जयेद्वज्रमुत्सृष्टं वर्जयेदन्तकश्चिरं त्वद्विधं तु न संक्रुद्धो लोकनाथः स राघवः। रामस्य धनुषः शब्दं श्रोष्यसि त्वं महास्वनं ततः क्रतुविसृष्टस्य निर्घोषमशनेरिव। इह शीघ्रं सुपर्वाणो ज्वलितास्या इवोरगाः इषवो निपतिष्यन्ति रामलक्ष्मणलक्षिताः। रक्षांसि परिनिघ्नन्तः कुर्यामस्यां समन्ततः असम्पातं करिष्यन्ति पतन्तः कङ्कवाससः। राक्षसेन्द्रमहासर्पान् स राम गरुडो महान् उद्धरिष्यति वेगेन वैनतेय इवोरगान्। अपनेष्यति मां दत्ता त्वत्ता शीघ्रमरिन्दमः असुरेभ्यः श्रियं दीप्तां विष्णुस्त्रीभिरिव क्रमैः।
जनस्थाने हतस्थाने निहते रक्षसां बले न शक्तेन त्वया रक्षः कृतमेतद् साधु वै आश्रमं तु तयोः शून्यं प्रविश्य नरसिंहयोः गोचरं गतयोर्भ्रात्रोरपनीता त्वया दम न हि गन्धमुपाघ्राय रामलक्ष्मणयोस्त्वया शक्यं संदर्शने स्थातुं शुनाशार्दूलयोरिव तस्य ते विग्रहे ताभ्यां युगग्रहणमस्थिरं वृत्रस्येवेन्द्र बाहुभ्यां बाहोरेकस्य निग्रहः क्षिप्रं तव सनाथो मे रामः सौमित्रिणा सह सोऽयम् अल्पम् इवादित्यः प्राणानादस्य ते शरैः गिरिं कुबेरस्य गतोऽथ वालयं सभां गतो वा वरुणस्य राज्ञः असंशयं दशरथेर्न मोक्ष्यसे महाद्रुमः कालहतो अशनेरिव इति श्रीमद् रामायणे सुन्दरकाण्डे एकविंशः सर्गः।